ओमथ श्री अर्धनारीश्वराष्टकम्। चाम्पेय गौरार्धशरीरकाये कर्पूर गौरार्धशरीरकाय धम्मीलकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविचर्चिताय कृतस्मराय विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत क्वणत कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्बोदरश्यामलतकुन्तलायै तटीप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै सुरनमहापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूया सदा तस्य समस्तसिद्धिः। चाम्पेय गौरार्धशरीरकाये कर्पूर गौरार्धशरीरकाय धम्मीलकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविचर्चिताय कृतस्मराय विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत क्वणत कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्बोदरश्यामलतकुन्तलायै तटीप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै सुरनमहापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूया सदा तस्य समस्तसिद्धिः। चाम्पेय गौरार्धशरीरकाये कर्पूर गौरार्धशरीरकाय धम्मीलकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै। चितारजः पुञ्जविचर्चिताय कृतस्मराय विकृतस्मराय नमः शिवाय च नमः शिवाय। झणत क्वणत कङ्कणनूपुराय पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवाय च नमः शिवाय। विशालनीलोत्पललोचनाय विकासिपङ्केरुहलोचनाय समेक्षणाय विषमेक्षणाय नमः शिवाय च नमः शिवाय। मन्दारमालाकलितालकाय कपालमालाङ्कितकन्धराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। अम्बोदरश्यामलतकुन्तलाय तटिप्रभाताम्रजटाधराय निरीश्वराय निखिलेश्वराय नमः शिवाय च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकाय समस्तसंहारकताण्डवाय जगज्जनन्ये जगदेकपित्रे नमः शिवाय च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलाय सुरन्महापन्नगभूषणाय शिवान्विताय च शिवान्विताय नमः शिवाय च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूया सदा तस्य समस्तसिद्धिः। चाम्पेय गौरार्धशरीरकाये कर्पूरगौरार्धशरीरकाय धम्मीलकायै च जटाधराय नमः शिवाय च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविचर्चिताय कृतस्मराय विकृतस्मराय नमः शिवाय च नमः शिवाय। झणत क्वणत कङ्कणनूपुराय पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवाय च नमः शिवाय। विशालनीलोत्पललोचनाय विकासिपङ्केरुहलोचनाय समेक्षणाय विषमेक्षणाय नमः शिवाय च नमः शिवाय। मन्दारमालाकलितालकाय कपालमालाङ्कितकन्धराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। अम्बोदरश्यामलतकुन्तलाय तटिप्रभाताम्रजटाधराय निरीश्वराय निखिलेश्वराय नमः शिवाय च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकाय समस्तसंहारकताण्डवाय जगज्जनन्ये जगदेकपित्रे नमः शिवाय च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलाय सुरन्महापन्नगभूषणाय शिवान्विताय च शिवान्विताय नमः शिवाय च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूया सदा तस्य समस्तसिद्धिः। इति श्री अर्धनारीश्वराष्टकं सम्पूर्णम्।